गोविंद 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 गोविंद। गुरुभ्यो नमः। हरिः ओम्। भवत्योर्ग्वै वा उदुम्बरः उदुम्बर ऊर्पशवः पशव ऊर्जा ऊर्जैव एवास्मै अस्मा ऊर्जम् ऊर्जं पशोनव अवरुन्धे रुन्धेन नागतश्रीः अगतश्रीर्महेन्द्रम् अगतश्रीरित्यगतश्रीः महेन्द्रं यजेत महेन्द्रमिति महा इन्द्रम् यजेतत्रयः त्रयो वै गतश्रियः गतश्रियः शुश्रुवान् गतश्रिय इति गतश्रियः शुश्रुवान् ग्रामणीः ग्रामणीराजन्यः ग्रामणीरिति ग्रामणीः तेषां महेन्द्रः महेन्द्रो देवता महेन्द्र इति महा इन्द्रः देवतायः यो वै स्वां देवतामतियजते अतियजते अतियजत इत्यतियजते स्वायै देवतायै च्यवते न परां प्राप्नोति पापीयान् भवति संवत्सरमिन्द्रम् संवत्सरमिति संवत्सरम् इन्द्रं यजेत संवत्सरगुंहि संवत्सरमिति संवत्सरम् हि व्रतन्न नाति स्वैव एवैनम् देवतेज्यमाना भूत्या इन्धे वसीयान् भवति संवत्सरस्य परस्तात् संवत्सरस्येति संवत्सरस्य परस्तादग्नये व्रतपतये पुरोडाशम् व्रतपतय इति व्रतपतये पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् वपेत् संवत्सरमेव संवत्सरमिति संवत्सरम् एवैनम् वृत्रम् जघ्निवागुंसमग्निः अग्निर्व्रतपतिः व्रतपतिरिति व्रतपतिः व्रतमा आलम्भयति
लम्भयति ततः ततोऽधि अधिकामम् कामै यजेत यजेतेति यजेत नासोमयाजी असोमयाजी सम् असोमयाजीत्यसोमयाजी सन्नयेत् नयेदनागतम् अनागतम् वै अनागतमित्यनागतम् वा एतस्य पयः पयो यः यो सोमयाजी असोमयाजीयते असोमयाजीत्यसोमयाजी यदसोमयाजी असोमयाजी सन्नयेत् असोमयाजीत्यसोमयाजी सन्नयेत् परिमोषः सन्नयेदिति सन्नयेत् परिमोष एव परिमोष इति परिमोषः एव सः स्वनृतम् अनृतम् करोति करोत्यथो अथो परा अथो इत्यथो परैव एव शिक्ष्यते शिक्ष्यते सोमयाजी सोमयाज्येव सोमयाजीति सोमयाजी एव सन्नयेत् नयेत् पयः पयो वै सोमः सोमः पयः पयः सान्नाय्यम् पयसा सान्नाय्यमिति सान्नाय्यम् पयसैव एव पयः पय आत्मन् धत्ते विवै वा एतम् प्रजया पशुभिः प्रजयेति प्रजया पशुभिरर्धयति पशुभिरिति पशुभिः अर्धयति वर्धयत्यस्य अस्य भ्रातृव्यम् यस्य हविर्निरुक्तम् पुरस्तात् निरुक्तमिति निः उक्तम् पुरस्तात् चन्द्रमा अभ्युदेति उदेति त्रेधा उदेतीत्यत् एति त्रेधा तण्डुलान् विभजेत् भजेद्ये ये मध्यमाः स्युस्तान् अग्नये दात्रे पुरोडाशमष्टाकपालम् कुर्यात् अष्टाकपालमित्यष्टाकपालम् कुर्याद्ये ये तानिन्द्राय प्रदात्रे दधन् प्रदात्र इति प्रदात्रे दधग्शरुये ये अनिष्ठास्तान् विष्णवे शिपिविष्टाय श्रुते शिपिविष्टायेति शिपिविष्टाय श्रुते चरमग्निः अग्निरेव एवास्मै
वै अस्मै प्रजाम् प्रजनयति प्रजामिति प्रजाम् प्रजनयति वृद्धाम् प्रजनयतीति प्रजनयति वृद्धामिन्द्रः इन्द्रः प्रयच्छति यच्छति यज्ञः यज्ञो वै विष्णुः विष्णुर्पशवः पशवः शिपिः शिपिर्यज्ञे यज्ञ एव पशुषु प्रतिष्ठति तिष्ठति न द्वे यजेत द्वे इति द्वे यजेत यत् पूर्वया सम्प्रति यजेत सम्प्रतीति सम्प्रति यजेतोत्तरया उत्तरया छम्बटे उत्तरयेत्युत्तरया छम्बट् कुर्याद्यत् यदुत्तरया उत्तरया सम्प्रति उत्तरयेत्युत्तरया सम्प्रति यजेत सम्प्रतीति सम्प्रति यजेत पूर्वया छम्बट् कुर्यान्न नेष्टिः इष्टिर्भवति न यज्ञः यज्ञस्तत् तदनु श्रीतमुख्यपगल्भः श्रीतमुखीति श्रीतमुखी अपगल्भो जायते अपगल्भ इत्यपगल्भः जायत एकामेव यजेत प्रगल्भः प्रगल्भोऽस्य प्रगल्भ इति प्रगल्भः अस्य जायते अनादृत्य तत् अनादृत्येत्यनादृत्य तद्वे द्वे इति द्वे एव यजेत यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पूर्वया लभते यजते आलभत इत्यालभते यजत उत्तरया देवताः उत्तरयेत्युत्तरया देवता एव पूर्वया अवरुन्ध इन्द्रियम् अवरुन्ध इत्यवरुन्धे इन्द्रियमुत्तरया देवलोकम् उत्तरयेत्युत्तरया देवलोकमिति देवलोकम् एव अभिजयति मनुष्यलोकम् अभिजयतीत्यभिजयति मनुष्यलोकमुत्तरया मनुष्यलोकमिति मनुष्यलोकम् उत्तरया भूयसः उत्तरयेत्युत्तरया भूयसा यज्ञक्रतोनिति यज्ञक्रतोन् उपैति एषा वै सुमना नाम सुमना इति सोमनाः नामेष्टिः
इष्टिर्यम् यमद्य अद्येजानम् ईजानम् पश्चात् पश्चाच्चन्द्रमाः चन्द्रमा अभ्युदेति उदेत्यस्मिन् उदेतीत्युदेति अस्मिन्नेव एवास्मै अस्मै लोके लोकेऽर्धुकम् अर्धुकम् भवति भवति दाक्षायण यज्ञेन सुवर्गकामः दाक्षायण यज्ञेनेति दाक्षायण यज्ञेन सुवर्गकामो यजेत सुवर्गकाम इति सुवर्गकामः यजेत पूर्णमासे पूर्णमासे सम् पूर्णमास इति पूर्णमासे सन्नयेत् नयेन्मैत्रावरुण्या मैत्रावरुण्यामिक्षया मैत्रावरुण्येति मैत्रावरुण्या आमिक्षयामावास्यायाम् अमावास्यायां यजेत अमावास्यायामित्यमावास्यायाम् यजेत पूर्णमासे पूर्णमासे वै पूर्णमास इति पूर्णमासे वै देवानां सुतः सुतस्तेषाम् तेषामेतम् एतमर्धमासम् अर्धमासम् प्रसुतः अर्धमासमित्यर्धमासम् प्रसुतस्तेषाम् प्रसुत इति प्रसुतः तेषाम् मैत्रावरुणी वशा मैत्रावरुणीति मैत्रावरुणी वशामावास्यायाम् अमावास्यायामनुबन्ध्या अमावास्यायामित्यमावास्यायाम् अनुबन्ध्यायते अनुबन्ध्येत्यनुबन्ध्या यत्पूर्वेद्युः पूर्वेद्युर्यजते यजते वेदिम् वेदिमेव एव तत् तत्करोति करोति यत् वत्सानपाकरोति अपाकरोति सदोहविर्धाने अपाकरोतीत्यपाकरोति सदोहविर्धाने एव सदोहविर्धाने इति सदः अविर्धाने एव सम्मिनोति मिनोति यत् यद्यजते यजते देवैरेव एव श्रुत्यागुं सम्पादयति पादयति सः स एतमर्धमासम् अर्धमासकं सधमादम् अर्धमासमित्यर्धमासम् सधमादम् देवैः सधमादमिति सधमादम् देवैः सोमम् पिबति यत् मैत्रावरुण्यामिक्षया मैत्रावरुण्येति मैत्रावरुण्या आमिक्षयामावास्यायाम् अमावास्यायां यजते अमावास्यायामित्यमावास्यायां यजते या यैव एवासौ देवानां वशानो बन्ध्या
बन्ध्येत्यनो बन्ध्या स्व एव सो इति सो एवैषा एषैतस्य एतस्य साक्षात् साक्षाद्वै साक्षादिति स अक्षात् वा एषः एष देवान् देवानभ्यारोहति अभ्यारोहति यः अभ्यारोहतीत्यभि आरोहति य एषाम् एषां यज्ञम् यज्ञमभ्यारोहति अभ्यारोहति यथा अभ्यारोहतीत्यभि आरोहति यथा खलु खलु वै श्रेयान् श्रेयानभ्यारूढः अभ्यारूढः कामयते अभ्यारूढ इत्यभि आरूढः कामयते तथा तथा करोति करोति यदि यद्यवविध्यति अवविध्यति पापीयान् अवविध्यतीत्यवविध्यति पापीयान् भवति भवति यदि यदि नावविध्यति अवविध्यति सदृङ् अवविध्यतीत्यवविध्यति सदृङ् व्यावृत्कामः सदृङ् इति सदृङ् व्यावृत्काम एतेन व्यावृत्काम इति व्यावृत् कामः एतेन यज्ञेन यज्ञेन यजेत यजेत क्षुरपविः क्षुरपविरिः क्षुरपविरिति क्षुरपविः ह्येषः एष यज्ञः यज्ञस्ताजक् ताजक् पुण्यः पुण्यो वा भवति भवति प्रवा मीयते मीयते तस्य तस्यैतत् एतद् व्रतम् व्रतम् नानृतम् अनृतम् वदेत् वदेन्न न मागुंसम् मागुंसमश्नीयात् अश्नीयान्न न स्त्रियम् स्त्रियमुप उपेयात् यान्न नास्य अस्य पल्पूलनेन पल्पूलनेन वासः वासः पल्पूलयेयुः पल्पूलयेयुरेतत् एतद्धि हि देवाः देवाः सर्वम् सर्वन्न न कुर्वन्ति कुर्वन्तीति कुर्वन्ति एष वै देवरथः देवरथो यत् देवरथ इति देवरथः यद्दर्शपूर्णमासौ दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ यो दर्शपूर्णमासौ दर्शपूर्णमासा विश्वा दर्शपूर्णमासाविति दर्शपूर्णमासौ इष्ट्वा सोमेन यजते यजते रथस्पष्टे रथस्पष्ट एव रथस्पष्ट इति रथस्पष्टे एवावसाने अवसाने वरे अवसान इत्यवसाने वरे देवानामव अवस्यति स्यत्येतानि एतानि वै मा अङ्गापरोवंशि संवत्सरस्य
अंगापरोगुंषेत्यंगा परोगुंषे संवत्सरस्य यते संवत्सरस्येति संवत्सरस्य यद्दर्शपूर्णमासौ दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् विद्वान् दर्शपूर्णमासौ दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजतेऽङ्गापरोगुंषे अंगापरोगस्येव अंगापरोगुंषेत्यंगापरोगुंषे एव संवत्सरस्य प्रति संवत्सरस्येति संवत्सरस्य प्रतिदधाति तथात्येते एते वै एते इत्येते वै संवत्सरस्य चक्षुषी संवत्सरस्येति संवत्सरस्य चक्षुषी यत् चक्षुषी इति चक्षुषी यद्दर्शपूर्णमासौ दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् विद्वान् दर्शपूर्णमासौ दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते ताभ्यामेव सुवर्गं लोकं सुवर्गमिति सुवहागं लोकमनो अनुपश्यति पश्यत्येषा वै देवानां विक्रान्तिर्यते विक्रान्तिरिति विक्रान्तिः दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते देवानामेव विक्रान्तिमनो विक्रान्तिमिति विक्रान्तिम् विक्रमते क्रमत एषः वै देवयानः पन्थाः देवयान इति देवयानः पन्थायते यद्दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते यः य एव देवयानः पन्थाः देवयान इति देवयानः पन्थास्तां तनो समारोहत्येतौ समारोहतीति आरोहति एतौ वै देवानागुं हरीयते हरि इति हरि यद्दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य
एवं विद्वान् विद्वान् दर्शपूर्णमासौ दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्श पूर्णमासौ यजते यौ यावेव एव देवानागौ हरिताभ्याम् हरि इति हरि ताभ्यामेव एवैभ्यः एभ्यो हव्यम् वहति वहत्येतत् एतद्वै वै देवानामास्यम् आस्यय्यत् यद्दर्शपूर्णमासौ दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ सादिति स अक्षात् देवानामास्ये जुहोत्येषः एष वै हविर्धानीयः हविर्धानीति हविः धानी यो दर्शपूर्णमासयाजी सायं प्रातः दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजी सायं प्रातरग्निहोत्रम् सायं प्रातरिति सायं प्रातः अग्निहोत्रं जुहोति अग्निहोत्रमित्यग्निहोत्रं जुहोति यजते दर्शपूर्णमासावहरः दर्शपूर्णमासाविति दर्शपूर्णमासौ अहरहरः विद्धानिनाम् अहरहरित्यहः हविर्धानिनागं सुतः हविर्धानिनामिति हविः धानिना सुतो यः य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते हविर्धान्यस्मि हविर्धानीति हविः धानी अस्मीति इति सर्वमेव अस्य बर्हिष्यम् दत्तं भवति देवा वै वा अहर्यज्ञियम् यज्ञियन्न नाविन्दन् अविन्दन्ते ते दर्शपूर्णमासावपुनन् दर्शपूर्णमासाविति दर्शपूर्णमासौ अपुनन्तौ तौ वै वा एतौ पूतौ मेध्यौ यद्दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते पूतामेव एनौ मेध्यौ यजते
यजते न नामावास्यायाम् अमावास्यायाम् च अमावास्यायामित्यमावास्यायाम् च पौर्णमास्याम् पौर्णमास्याम् च पौर्णमास्यामिति पौर्णमास्याम् च स्त्रियमुप उपेयात् इयाद्यत् यदुपेयात् उपेयान्निरिन्द्रियः उपेयादित्युपैयात् निरिन्द्रियः स्यात् निरिन्द्रिय इति निः इन्द्रियः स्यात् सोमस्य सोमस्य वैराज्ञः राज्ञोऽर्धमासस्य अर्धमासस्य रात्रयः अर्धमासस्येत्यर्धमासस्य रात्रयः पत्रयः पत्रय आसन् तासाममावास्याम् अमावास्याम् च अमावास्यामित्यमावास्याम् च पौर्णमासीम् च पौर्णमासीमिति पौर्णमासीम् च नोप उपैते ऐते तेनम् ते इति ते समनह्येताम् अनह्येताम् तम् तैयक्ष्मः यक्ष्म आर्चते आर्च्छद्राजानम् राजानैयक्ष्मः यक्ष्म आरते आरदिति इति तत् तद्राजयक्ष्मस्य राजयक्ष्मस्य जन्म राजयक्ष्मस्येति राजयक्ष्मस्य जन्म यत्पापीयान् अभवत् तत्पापयक्ष्मस्य पापयक्ष्मस्य यत् पापयक्ष्मस्येति पापयक्ष्मस्य जायाभ्यामविन्दते अविन्दत्तते तज्जायेन्यस्य यः य एतेषाम् यक्ष्माणाम् जन्म वेदना नैनम् एनमेते यक्ष्मा विन्दन्ति सः स एते इत्येते एव नमस्यन्नुपाधावत् अधावत्ते ते अब्रूताम् ते इति ते अब्रूताम् परम् वृणावः आवम् देवानाम् भागधे असावा भागधे इति भागधे असावावत् आवदधि अधिदेवाः देवानिज्यांते इज्यांता इति तस्मात् सदृशीनाम् रात्रीनाममावास्यायाम् च अमावास्यायामित्यमावास्यायाम् च पौर्णमास्याम् च पौर्णमास्यामिति पौर्णमास्याम् च
च देवाः देवा युज्यन्ते युज्यन्त एते एते इत्येते हि देवानां भागधे भागधे भागधाः भागधे इति भागधे भागधा अस्मै भागधा इति भागधाः अस्मै मनुष्याः मनुष्या भवन्ति भवन्ति यः य एवं वेद भूतानि भूतानि क्षुधमघ्नन् सद्यो मनुष्या अर्धमासे देवाः अर्धमास इत्यर्धमासे देवा मासि पितरः संवत्सरे वनस्पतयः संवत्सर इति संवत्सरे तस्मादहरहर्मनुष्याः अहरहरित्यहः मनुष्या असनमिच्छन्ते इच्छन्ते अर्धमासे देवाः अर्धमास इत्यर्धमासे देवा युज्यन्ते मासि पितृभ्यः क्रियते पितृभ्य इति पितृभ्यः क्रियते संवत्सरे वनस्पतयः संवत्सर इति संवत्सरे वनस्पतयः फलं गृह्णन्ति यः य एवं वेदहन्ति क्षुधम् भ्रातृव्यमिति भ्रातृव्यम् श्रियः कान्ताय कल्याण निधये